नमो नमः। अहं डॉक्टर मधुबाला सिन्हा, राजकीयसंस्कृतमहाविद्यालयीया प्राध्यापिका अस्मि। अद्य अहं छात्राणां कृते नाटकम् इति विषयम् अधिकृत्य पाठं प्रस्तुष्यामि। अवस्थानुकृतिर्नाट्यं रूपकं तत्समारोपात् इति 10 रूपके वर्तते। वस्तु नेता रसस्तेषां भेदकः। धनञ्जयमहोदयानुसारं नाटके तत्त्वत्रयं प्रमुखं, तदाश्रितं च नाटकस्य विभाजनं। नाटके रसस्य महत्त्वम् अधिकं। रसनिष्पत्त्यै आनन्दोपलब्ध्यै च नाटकानां रचना भवति। नाटकेषु अभिनयादिप्रदर्शनात्, वेशभूषाद्य अलङ्करणात्, प्राकृतिकदृश्यसंयोजनात्, नृत्यगीत लास्यविलासात् न केवलं सचेतसाम् एव रसास्वादः भवति, अपितु आबालवृद्धजनानां मनोरञ्जनं भवति। उक्तञ्च भरतेन, न तज्ज्ञानं न तत्शिल्पं न सा विद्या न सा कला नासौ योगो न तत्कर्म नाट्ये यस्मिन् यन्न दृश्यते। नाट्योत्पत्तिविषये अनेके सिद्धान्ताः विचाराः वा प्राप्यन्ते। ते च: प्रथमः अनुकरणसिद्धान्तः। नाटकानि अनुकरणस्य परिणामभूतानि सन्ति। अनुकरणस्यापि लक्ष्यम् आनन्दानुभूतिरेव भवति। दैवीसिद्धान्तः इति तु द्वितीयः सिद्धान्तः। नाट्यशास्त्रदृष्ट्या नाट्यस्य उत्पत्तिः त्रेतायुगे ब्रह्मणः कृता। तृतीयः ऋग्वेदतः नाट्योत्पत्तिसिद्धान्तः। सिल्वालेवी, मैक्स् मूलरादि पाश्चात्यविद्वांसः ऋग्वेदतः एव नाट्योत्पत्ति स्वीकुर्वन्ति। चतुर्थः लोकनृत्यविषयकः सिद्धान्तः। पाश्चात्यविद्वान् मैक्डोनल्ड् लोकनृत्यात् अस्योत्पत्तिं स्वीकरोति। पञ्चमः पुत्तलिकानृत्यविषयकः सिद्धान्तः। प्रोफेसर् पिशेल् महोदयानुसारं पुत्तलिकानृत्येन नाटकानाम् उत्पत्तिर्जाता। एवमेव छायानाटकसिद्धान्तः, यूनानी नाटकसिद्धान्तः, धार्मिकोत्सवसिद्धान्तः इत्यादयः बहवः अन्ये सिद्धान्ताः अपि प्रचलिताः सन्ति। एतेषु भरतमतानुसारं दैवीसिद्धान्त एव भारतीयः सिद्धान्तः अस्ति। नाट्यं सर्वेषाम् अभीष्टं साधयति। अस्य महत्त्वं भरतेन नाट्यशास्त्रे सविस्तरं व्याख्यायते। तत्रस्ति दुःखार्तानां, श्रमार्तानां, शोकार्तानां, तपस्विनां विश्रान्तिजननं काले नाट्यमेतत् भविष्यति। धर्म्यं यशस्यमायुष्यं हितं बुद्धिविवर्धनं लोकोपदेशजननं नाट्यमेतत् भविष्यति। भारतीयाः संस्कृति वेदमूलाः। नाट्यं च वेदमूलम्। अत्र ऋग्वेदात् पाठ्यं, यजुर्वेदात् अभिनयः, सामवेदात् सङ्गीतम्, अथर्ववेदात् च रससामग्री गृह्यते। काव्यं तु श्रवणेनैव जनाः प्रभावयितुं समर्थः, किन्तु नाटकं तु नेत्रज्ञानेनैव हृदयं चमत्करोति। रूपकानां 10 भेदाः प्रोक्ताः धनञ्जयमहोदयेन। अवस्थानुकृतिर्नाट्यं रूपं दृश्यतयोच्यते। रूपकं तत्समारोपात् 10 दैव रसाश्रयं। नाटकं सप्रकरणं, भानः, प्रहसनं, डिमः, व्यायोग, समवकारो, विध्यङ्केहा मृगाः इति। भारतीय नाटककाराणां सहप्रयत्न
सदा भवति येन नायकस्य चरित्रं पवित्रं सन्तिष्ठत्येव न कालुष्यस्य लेशोऽपि तन्मनागपि संस्पृश्येत्। नायकचरित्रस्य रक्षार्थं सदैव प्रयत्नः कृतो अभूत्। दशरूपके कथितम् अस्ति यत् तत्रानुचितं किञ्चिन्नायकस्य रसस्य वा विरुद्धं तत् परित्याज्यम् अन्यथा वा प्रकल्पयेत्। रूपकेषु न केवलं राजवंशोत्पन्नानां वा महामानवानां चरित्राणि समुल्लिख्यन्ते, अपितु तत्र सामान्यानाम् अपि जनानां वृत्तम् आलिख्यते। उक्तञ्च साहित्यदर्पणे प्रख्यातवंशो राजर्षि धीरोदात्त प्रतापवान् इत्येतद् यत् कथितं तत्तु नाटकाभिधेयं रूपकं लक्ष्यीकृत्य उक्तं। रूपकेषु नाटकं मुख्यम् अस्ति, अतः रूपकं नाटकम् उच्यते। प्रकृतित्वात् यथान्येषा भूयो रसपरिग्रहात् सम्पूर्णलक्षणत्वात् च पूर्वं नाटकम् उच्यते। नाटकेषु पञ्चाङ्कतः दशाङ्कानि भवन्ति। अत्र कथावस्तुनः विकासार्थं पञ्च अर्थप्रकृतयः के अर्थप्रकृतयः सन्ति? बीज, बिन्दु, प्रकरी, कार्य, पताकाः। पञ्चावस्थाः काकावस्थाः: आरम्भ, यत्न, प्राप्त्याशा, नियताप्ति, फलागमाः। पञ्च सन्धयश्च मुख, प्रतिमुख, गर्भ, विमर्श, निर्वहानि भवन्ति। यस्मिन् नाटके दशाङ्कानि भवन्ति तद् महानाटकम् इति कथ्यते। बालरामायणं, हनुमन्नाटकादीनि महानाटकानि सन्ति इति शम्।